नमः सर्वबुद्धबोधिसत्त्वेभ्यः। Tathagata Ushnisham Sitatapatram Aparajitam Pratyangiram Dharni Nahamah सर्वबुद्धबोधिसत्त्वेभ्यः नमः सप्तानां सम्यक् सम्बुद्धकोटीनां सश्रावकसङ्घानां नमो लोके अर्हन्तानां नमः श्रोतापन्नानां नमः सकृदागामीनां नमः अनागामीनां नमो लोके सम्यक्तानां सम्यक् प्रतिपन्नानां नमो देवर्षीणां नमः सिद्धविद्याधारशीणां शापानुग्रहसमर्थानां नमो ब्रह्मणे नम इन्द्राय नमो भगवते रुद्राय उमापतिसहीयाय नमो भगवते नारायणाय लक्ष्मी पञ्चमहामुद्रा नमस्कृताय नमो भगवते महाकालाय त्रिपुरनगरविद्रपणकाराय अधिमुक्तिकश्मशानवासिने मातृकर्णनमस्कृताय नमो भगवते तथागतकुलाय नमो भगवते पद्मकुलाय नमो भगवते वज्रकुलाय नमो भगवते मणिकुलाय नमो भगवते गजकुलाय नमो भगवते दृढशूरसेन प्रहरणराजाय तथागतायार्हते सम्यक् सम्बुद्धाय नमो भगवते अमिताभाय तथागतायार्हते सम्यक् सम्बुद्धाय नमो भगवते अक्षोभ्याय तथागतायार्हते सम्यक् सम्बुद्धाय नमो भगवते भैषजगुरुवैडूर्यप्रभराजाय तथागतायार्हते सम्यक् सम्बुद्धाय नमो भगवते सम्पुष्पितसालेन्द्रराजाय तथागतायार्हते सम्यक् सम्बुद्धाय नमो भगवते शाक्यमुनये तथागतायार्हते सम्यक् सम्बुद्धाय नमो भगवते रत्नकुसुमकेतुराजाय तथागतायार्हते सम्यक् सम्बुद्धाय तेषां नमस्कृत्वा इमां भगवतस्तथागत उष्णीषं सितातपत्रं नमो अपराजितं प्रत्यङ्गिरं सर्वभूतग्रहनिग्रहकरणिं परविद्याछेदानिम् अकालमृत्युपरित्रणकरीं सर्वबन्धनमोक्षणीं सर्वदुष्टदुःस्वप्ननिवारणीं चतुरशीतीनां ग्रहसहस्राणां विध्वंसनकरीं अष्टाविंशतीनां नक्षत्राणां प्रसादनकरीं अष्टानां महाग्रहाणां विध्वंसनकरीं सर्वशत्रुनिवारणीं घोरं दुःस्वप्नानां च नाशनीं विषशस्त्र अग्नि उत्तरणीं अपराजितं महाघोरं महाबलां महाचण्डं महादीप्तं महातेजं महाश्वेतां महाजलं महाबलपण्डरवासिनि। आर्यतारा भ्रिकुचीं चैव विजय वज्रमालेति विश्रुतम् पद्मं कं वज्रजिह्व च माला चैव अपराजिता वज्रदण्डी विशाला च सन्धवै देवपूजितम् सौम्यरूपं महाश्वेता आर्यतारा महाबला अपरा वज्रशङ्कला चैव वज्रकौमारी कुलन्धरी वज्रहस्ता च महाविद्या काञ्चनमालिका कुसुम्भारत्न चैव वैरोचना कुल अर्थानाम् उष्णीष विजृम्भमाणा च स वज्रकनकप्रभलोचना वज्रदुर्णी च श्वेता च कमलाक्षी शशिप्रभा इत्येते मुद्रागणा सर्वे रक्षं कुर्वन्तु मम सर्वसत्त्वानां च। ॐ ऋषिगणप्रशस्ताय सर्वतथागत उष्णीषाय हुं ध्रुं चम्भानकर हुं ध्रुं स्तम्भानकर हुं ध्रुं मोहनकर हुं ध्रुं मथानकर हुं ध्रुं हरविद्या संरक्षणकर हुं ध्रुं सर्वदुष्टानां स्तम्भानकर हुं ध्रुं सर्वयक्षराक्षसग्रहणं विध्वंसनकर हुं ध्रुं चतुरशीतीनां ग्रहसहस्रणं विध्वंसनकर हुं ध्रुं अष्टाविंशतीनां नक्षत्राणां प्रसादनकर हुं ध्रुं अष्टानां महाग्रहाणाम् उत्सादनकर हुं ध्रुं रक्ष रक्ष मां भगवंस्तथागत उष्णीष सितात्तपत्र महावज्र उष्णीष महाप्रत्यङ्गिरे महासहस्रभुजे सहस्रशीर्षे कोटिशतसहस्रनेत्रे अभेद्य ज्वलिता दटक महावज्रोदार त्रिभुवनमण्डल ॐ स्वस्तिर्भवतु मां मामा। राजभया चोरभया उदकभया अग्निभया विषभया शस्त्रभया परचक्रभया दुर्भिक्षभया अशानिभया अकालमृत्युभया धरणिभूमिकम्पाभया उल्कापातभया राजदण्डभया सुपर्णिभया नागभया विद्युद्भया देवग्रहा नागग्रहा यक्षग्रहा राक्षसग्रहा प्रेतग्रहा पिशाचग्रहा भूतग्रहा गुम्भण्डग्रहा पूतनग्रहा कच्चपूतनग्रहा स्कन्दग्रहा अपस्मारग्रहा उन्मादग्रहा छायाग्रहा रेवतीग्रहा जमिखग्रहा खण्डकमिनिग्रहा ओजाहारिण्या गर्भाहारिण्या जाताहारिण्या जीविताहारिण्या रुधिराहारिण्या वसाहारिण्या मांसाहारिण्या मेदाहारिण्या मज्जाहारिण्या वान्ताहारिण्या अशुच्याहारिण्या चिचाहारिण्या तेषां सर्वेषां सर्वग्रहाणां विद्यां छिन्दयामि कीलयामि परिव्रजाककृतं नित्यं छिन्दयामि कीलयामि। टाकटाकिनी घृतं नित्यं छिन्दयामि कीलयामि महापशुपतिरुद्रघृतं नित्यं छिन्दयामि कीलयामि नारायण पञ्चमहामुद्रा घृतं नित्यं छिन्दयामि कीलयामि तत्त्वगरुडसहीयाय घृतं नित्यं छिन्दयामि कीलयामि महाकालमातृकर्णसहीयाय घृतं नित्यं छिन्दयामि कीलयामि कापालिकघृतं नित्यं छिन्दयामि कीलयामि जयकर मधुकर सर्वार्थसाधकघृतं नित्यं छिन्दयामि कीलयामि चतुर्भगिनी भ्रातृपञ्चमसहीयाय घृतं नित्यं छिन्दयामि कीलयामि भृङ्गिरिच्चिकानन्दिकेश्वरगणपतिसहीय घृतं नित्यं छिन्दयामि कीलयामि नग्नश्रमणघृतं नित्यं छिन्दयामि कीलयामि अर्हन्तघृतं नित्यं छिन्दयामि कीलयामि वीतरागघृतं नित्यं छिन्दयामि कीलयामि वज्रपाणिगुह्यक अतिपतिघृतं नित्यं छिन्दयामि कीलयामि रक्ष रक्ष माम् भागवत तथागत उष्णीषं सितात्तपत्रं नमोऽस्तु ते असित अनल अर्कप्रभस्फुट विकसितात्तपत्रे ज्वल ज्वल धक धक विधक विधक धर धर विधर विधर छिन्द छिन्द भिन्द भिन्द हुं हुं फट् फट् स्वाहा हे हे फट् अमोघ फट् अप्रतिहत फट् वरप्रद फट् असुरवित्रापक फट् सर्वदेवेभ्यः फट् सर्वनागेभ्यः फट् सर्वयक्षेभ्यः फट् सर्वराक्षसेभ्यः फट् सर्वगरुडेभ्यः फट् सर्वगन्धर्वेभ्यः फट् सर्व असुरेभ्यः फट् सर्वकिन्नरेभ्यः फट् सर्वमहोरगेभ्यः फट् सर्वमानुषेभ्यः फट् सर्व अमानुषेभ्यः फट् सर्वभूतेभ्यः फट् सर्वपिशाचेभ्यः फट् सर्वगुम्भाण्डेभ्यः फट् सर्वपूतनेभ्यः फट् सर्वगटपूतनेभ्यः फट् सर्वदुर्लङ्घितेभ्यः फट् सर्वदुष्प्रेक्षितेभ्यः फट् सर्वज्वरेभ्यः फट् सर्व अपस्मारेभ्यः फट् सर्वश्रमणेभ्यः फट् सर्वदीर्घिकेभ्यः फट् सर्व उत्मादेभ्यः फट् सर्वविद्याराज आचारेभ्यः फट् जयकर मधुकर सर्वार्थसाधकेभ्यः फट् सर्वविद्या आचारेभ्यः फट् चतुर्भगिनीभ्यः फट् वज्रकौमारी कुलन्धरी महाविद्याराजेभ्यः फट् महाप्रत्यङ्गिरेभ्यः फट् वज्रशङ्कलाय फट् महाप्रत्यङ्गिरराजाय फट् महाकालाय महामातृकर्णनमस्कृताय फट् वैष्णवीये फट् ब्रह्मणीये फट् अग्नीये फट् महाकालीये फट् कालादण्डीये फट् इन्द्रिये फट् रौद्रीये फट् चामुण्डीये फट् कालरात्रिये फट् कापालीये फट्। อธิมุตติกश्मशानवासिनी ये ये के चित्तसत्त्वा तुष्टचित्ता पापचित्ता रौद्रचित्ता विद्वेष अमैत्रचित्ता उत्पादयन्ति कीलयन्ति मन्त्रयन्ति जापन्ति जुह्वन्ति ओजाहारा गर्भाहारा रुधिराहारा वसाहारा मज्जाहारा जाताहारा जीविताहारा माल्याहारा गन्धाहारा पुष्पाहारा फलाहारा सस्याहारा पापचित्ता दुष्टचित्ता रौद्रचित्ता यक्षग्रह राक्षसग्रह प्रेतग्रह पिशाचग्रह भूतग्रह कुम्भाण्डग्रह स्कन्दग्रह उन्मादग्रह छायाग्रह अपस्मारग्रह डाकडाकिनीग्रह रेवतीग्रह जामिखग्रह शकुनिग्रह मन्त्रनन्दिकग्रह लम्बिकग्रह हनुकण्ठपाणिग्रह ज्वर एकाहिक द्वैतीयक त्रैतीयक चतुर्धक नित्य ज्वर विषम ज्वर वातिक पायितिक श्लेष्मिक सन्निपातिक सर्वज्वर शिरोर्ति अर्ध अवभेदक अरोचक अक्षिरोगं नसरोगं मुखरोगं हृदरोगं गलगृहं कर्णशूलं दन्तशूलं हृदयशूलं मर्मशूलं पार्श्वशूलं पृष्ठशूलम् उदरशूलं कक्षिशूलं वस्तिशूलम् ऊरुशूलं जङ्घाशूलं हस्तशूलं पादशूलं सर्वाङ्गप्रत्यङ्गशूलं भूतवेताडडाकडाकिनी ज्वर ददृकाण्डुखिटिभलूता वै सर्पलोहालिङ्ग शोषत्रासगरविषयोग अग्नि उत्तकमारवैरकान्तार अकालमृत्यु त्रैबुक त्रैलटक वृश्चिक सर्पनकुल सिंहव्याघ्र रक्ष मृग स्वपरजीवतेषां सर्वेषां सितात्तपत्रं महावज्र उष्णीषं महाप्रत्यङ्गिरं यावत्त्वादशयोजनाभ्यन्तरेण सीमाबन्धं करोमि दिशाबन्धं करोमि पारविद्याबन्धं करोमि तेजोबन्धं करोमि हस्तबन्धं करोमि पादबन्धं करोमि सर्वाङ्गप्रत्यङ्गबन्धं करोमि तद्यथा ॐ अनले अनले विषादे विषादे वीरवज्रधरे बन्धबन्धनि वज्रपाणि फट् हुं ध्रुं फट् स्वाहा नमः सत्थागताय सुगताय अर्हते सम्यक् सम्बुद्धाय सिद्ध्यन्तु मन्त्रपादा स्वाहा नमः सर्वबुद्धबोधिसत्त्वेभ्यः नमः सप्तनं सम्यक् सम्बुद्धकोटिनम्।